केशी केशीविषं केशीबिभर्ति रोदसी केशीविश्वं स्वदृशे केशीदं ज्योतिरुच्यते मुनयो वातरशना, विशङ्गावसते मला पातस्यानुध्राजीयन्ति यद्देवासो अवीक्षत उन्मदितामौनेयेन वात आतस्थिमा वयं शरीरेदस्माक्यूयं मर्तासो अभिपश्यथ अन्तरिक्षेण पतति विश्वारूपावचाकशल् मुनिर्देवस्य देवस्य सौहृत्याय सखाहितः वातस्य अथो देवेशितो मुनिः उभौ समुद्रावाक्षेति यश्च पूर्पतापर अप्सरसाङ्गन्धर्वाणाम् मृगाणाञ्चरणे चर्न केशी केतस्य विद्वान् सखास्वादुर्मदि स्माकुनन्नमा केशीविषस्य पात्रेण यद्रुद्रेणापिबल् सः तदेव अवहितं देवा उन्नयथा पुनः उता यद्रप त्वं हि विश्वभेषवानान्दूतीयसे आत्वागमं शन्तातिभि अथो अरिष्टतातिभि दक्षन्ते भद्रमाभारुषं परायक्ष्मं सुवामिते त्रायन्त इह देवा त्रायतामरुतां गणः त्रायन्तां विश्वा भूतानि यथायमरपा आप इद्वा उभेशजी भेषजी आपो अमीपचातनी आप सर्वस्य भेषजी तास्ते कृण्वन्तु भेषज हस्ताभ्यां दशशाखाभ्यां जिह्वा वाचः पुरोगवी अनामयितुभ्यान्त्वा ताभ्यान् त्वोपस्पृशामसि